नमो नमः। अत्र भवतां भवतीनां समेषां छात्राणाम् अभिनन्दनं वन्दनं च। अहमस्मि डॉक्टर परमेशः श्रीलालबहादुरशास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयतः। अद्यतनविषयः वर्तते अजन्ते नपुंसकलिङ्गशब्दाः इति। वयं सर्वेपि जानीमः, गतदिने वयं भिन्नभिन्नशब्दानां कथं रूपाणि चलन्ति, कथं रूपाणि भवन्ति इति विषये ज्ञातवन्तः। अद्य अजन्ते नपुंसकलिङ्गशब्दाः कथं भवन्ति इति वयं विचारयामः। पश्यन्तु, अकारयुक्तः अकारः येषां शब्दानाम् अन्ते वर्तते तादृशशब्दाः वर्तन्ते ज्ञानं, कतर, अन्यतर, एकतर। आकारः यत्र वर्तते, आ जिनके अंत में है ऐसे हैं श्री, पा। ई जिनके अंत में है ऐसे शब्द हैं बारी, दधी। ई जिनके अंत में है ऐसे शब्द हैं धी इत्यादि। ऊ जिनके अंत में है ऐसे सु, मधु इत्यादि शब्द। ऊकार जिनके अंत में है ऐसे शुलु। ऋकार जिनके अंत में है ऐसे ध्री, त्रि इत्यादि शब्द। ओकार जिनके अंत में है ऐसे प्रद्यो, प्ररई। ऐकार जिनके अंत में है और औकार जिनके अंत में है ऐसे शब्द सुनौ इत्यादि शब्द। तो एवं भूताः अनेके शब्दाः सन्ति। अजन्त नपुंसकलिङ्गे येषां शब्दानां प्रयोगः भवति। नपुंसकलिङ्गान्त शब्दाः अपि केचन भवन्ति। तेषां लिङ्गं पूर्वमेव निर्धारितं भवति। तेषामपि प्रक्रियां वयम् अस्मिन् अवसरे अवगच्छामः। इनकी प्रक्रिया जानने के बाद ही हम नपुंसकलिंग शब्दों का प्रयोग अपने व्यवहार में कर सकेंगे और उससे हमारी भाषा भी दृढ़ हो सकेगी। देखते हैं, यहाँ विशेष कुछ कार्य होते हैं। उन विशेष कार्यों को हम अपने यदि मन में धारण कर लेंगे तो हमें नपुंसकलिंग शब्दों को बनाने में कोई दिक्कत नहीं आएगी। देखिए, प्रथमा द्वितीया, केवल प्रथमा विभक्ति और द्वितीय विभक्ति में ही अंतर होता है। अन्य प्रायः सभी रूप समान होते हैं। कहीं कहीं किन्हीं किन्हीं शब्दों का कुछ परिवर्तन होता है। नोचेत सर्वेषां अपि समानान्तक शब्दानां समान रूपाणि भवन्ति इति अस्माभिः ज्ञेयं भवति। अत्र पश्यन्तु, एकं सूत्रमस्ति अतो अम्। एतत् सूत्रं ज्ञानम् इति रूपं निष्पादयति। ज्ञानं भवति अत्र, तत्र आसीत् रामः और अत्र भवति ज्ञानम्। अतो अंगात् क्लीबात् सु अमो अम्। एतत् कथयति अदन्ते इति वर्णः वर्तते। अकारः अन्ते अस्ति, नपुंसकलिङ्गे च अस्ति, तदा सु इत्यस्य स्थाने अम् और अम् इत्यस्य स्थाने अपि अम् आदेशः भवति। अमी पूर्वा इत्यनेन पूर्व रूपम भवति, तेन ज्ञान शब्दः निष्पद्यते। पश्यामः, यहाँ देखिए आप, ज्ञान शब्द है, प्रातिपदिक संज्ञा हो गई। ज्ञान शब्द से सु आया, ज्ञान शब्द से सु के स्थान पर अम हो गया अतो अम सूत्र से, जो पूर्व में मैंने आपको बताया। अम करने से अमी पूर्वा से पूर्व रूप आका करके ज्ञानम शब्द बना। देखिए, ज्ञानम अस्ति एवं प्रयोगः अस्माभिः कर्तुं शक्यते। एवमेव द्वितीयं रूपं भवति ज्ञाने। अत्र किञ्चित् अस्माभिः अवगन्तव्यम्। एकं रूपं यदि वयम् अवगमिष्यामः, सर्वस्य अपि प्रयोगः अस्माभिः दृढगोचरः भवति, अस्माकं मनसि दृढः भवति इति अस्माभिः अवगन्तव्यम्। इदानीम् अस्माकं द्वितीयप्रयोगः वर्तते ज्ञाने इति प्रयोगः। तत्र पश्यन्तु, सूत्राणि कानिचन प्रवृत्तानि भवन्ति। नपुंसकाच्च इति एकं सूत्रं स्वीकरोति। यस्येति च इत्यनेन सूत्रेण लोपः प्राप्तः भवति, किन्तु ओङ्गः श्यां प्रतिषेधो वाच्या इत्यनेन लोपस्य निषेधः भवति। बालानां हितदृष्ट्या बहुव्याख्यानं न क्रियमाणमस्ति, संक्षेपेण विषयः उपस्थाप्यमानः वर्तते। यदि दृष्टि अस्माकं परिवृत्ता वर्तते तर्हि वयम् अवश्यम् अर्थं कर्तुं शक्नुमः। तो अत्र ज्ञाने इति शब्दः अस्माभिः साधनीयः वर्तते। तत्र ज्ञानशब्दात् अस्माकं प्रत्ययः भवति औ प्रत्ययः, ज्ञान औ इति रूपं भविष्यति। सूत्रम् अस्माकम् अस्ति प्रकृतसूत्रं नपुंसकाच्च। एतत् सूत्रं कथयति क्लीबे नपुंसकलिङ्गे ओङ्गः श्री स्यात्। ओङ्ग इत्यस्य स्थाने श्री भवति, श्री जाता। अनन्तरं यस्येति च इत्यनेन यः अकारः वर्तते, इकार अवर्णयोः लोपः इति लोपः प्राप्तः भवति, तर्हि अकारः ज्ञाने नकारोत्तरवर्तीयः अकारः वर्तते, तस्य लोपः प्राप्तः भवति।
यदि लोपः भविष्यति चेत् रूपम् अनिष्टं भविष्यति। तदर्थं वार्तिककारः कथयति औङ्गः श्यां प्रतिषेधो वाच्यः। अत्र षि इत्यस्य यदि औङ्गः षि यदि वर्तते तर्हि तत्र भसंज्ञकस्य अकारस्य लोपः न भवति। अतः लोपस्य निषेधः भवति, गुणः भविष्यति, रूपं भविष्यति ज्ञाने। तो भवन्तः ज्ञातवन्तः ज्ञानं ज्ञाने इति रूपद्वयम्। एवमेव प्रथमा बहुवचने अस्माभिः ज्ञेयमस्ति जशशोषि इति एकं सूत्रमस्ति। एतत् क्लीबलिङ्गे नपुंसकलिङ्गे जशसः शशसः च स्थाने सी प्रत्ययं करोति। तो शी भवति, तस्य शी प्रत्ययस्य किं भवति, सी सर्वनामस्थानम् इत्यनेन सूत्रेण एतत् सूत्रं तस्य शी इत्यस्य सर्वनामस्थानसंज्ञां करोति। यथा पूर्वं यत् सर्वनामस्थानसंज्ञकं सूत्रं वयं पठितवन्तः तद् अनपुंसके करोति, सुड अनपुंसकम्। तो नपुंसकं विहाय करोति तत् सूत्रम्, अतः एकम् अत्र नपुंसी एतस्य शी प्रत्ययस्य सर्वनामस्थानसंज्ञां कर्तुं सूत्रम् आगतमस्ति। नपुंसकस्य झलचः तेन किं भविष्यति, झलन्तस्य अजन्तस्य च क्लीबस्य नुम् स्यात् सर्वनाम स्थाने। तो सर्वनाम स्थान संज्ञक शी प्रत्यय वर्तते। ज्ञान शी इत्यस्य इकारः अवशिष्यते। पुनः एतेन नपुंसकस्य झलचा इत्यनेन सूत्रेण नुमागमः भविष्यति। यदा नुमागमः भविष्यति तदा भविष्यति ज्ञान नुम् शी इत्यस्य ई अस्ति। इदानीं यदा न आगतं ज्ञान न ई इति जातं तदा उपदा दीर्घः भवति। उपदायाः दीर्घकरणेन अस्माकं रूपं भवति ज्ञानान् इति। ईकारः अन्ते वर्तते, तस्य योजनं भविष्यति, तदा रूपं सेत्स्यति ज्ञानानि। तर्हि रूपाणि जातानि ज्ञानं ज्ञाने ज्ञानानि। एवं अस्माभिः एकवारं यदि रूपं ज्ञातं तर्हि अस्माकं सर्वस्यापि रूपस्य स्पष्टता भवति। संबोधने एकम् अपरमपि अस्माभिः द्रष्टव्यं। तत्र ज्ञानधन सु आगतं। सु इत्यस्य सु यदस्ति तस्य अम् जातम्, अम् पूर्वा पुरुरूप जातं, मकारस्य लोपः भविष्यति संबोधने। तदा मकारस्य यदा लोपः भवति तदा रूपं भविष्यति हे ज्ञान। एवं तो हे ज्ञान, हे ज्ञाने, हे ज्ञानानि। अन्य सर्वं रूपं तु रामवत् भविष्यति। यदि रामशब्दस्य रूपाणि अस्माभिः यदि गतानि वर्तन्ते तर्हि अवश्यं वयं ज्ञानशब्दस्य सर्वाणि अपि रूपाणि वयं साधयितुं शक्नुमः। तेषां रूपाणां सम्यक् सुष्ठु ज्ञानं कर्तुं शक्नुमः। एकवारं वयं सर्वाणि रूपाणि पश्यामः कथं रूपाणि जातानि। ज्ञानं ज्ञाने ज्ञानानि, ज्ञान हे ज्ञान हे ज्ञाने हे ज्ञानानि, ज्ञानं ज्ञाने ज्ञानानि, ज्ञानेन ज्ञानाभ्यां ज्ञानहि, ज्ञानाय ज्ञानाभ्यां ज्ञानेभ्यः, ज्ञानात् ज्ञानात् ज्ञानाभ्यां ज्ञानेभ्यः, ज्ञानस्य ज्ञानयोः ज्ञानानां, ज्ञाने ज्ञानयोः ज्ञानेषु। पश्यन्तु सूत्राणि अस्माभिः साररूपेण लिखितानि वर्तन्ते। अतो अम् इत्यनेन अम् भवति उभयत्रापि। यत्र यत्र वयं तत्तद्वर्णेन अस्माभिः लिखितमस्ति तत्र तत्र वयम् अवगन्तुं शक्नुमः। एङ्घर्ष्वात् सम्बुद्धे इत्यनेन सूत्रेण तस्य लोपः भवति। अनन्तरमस्ति नपुंसकाच्च आद्गुणः गुणः भवति। नपुंसकाच् इत्यनेन शी भवति। जससोषि इत्यनेन शी भवति बहुवचने। उभयत्रापि जशसः शशसः च स्थाने। पुनः नपुंसकस्य झलचा सर्वनाम स्थाने इत्यनेन नकारः भवति। तो ज्ञानानि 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 इति रूपाणि सिद्ध्यन्ते। अत्र पश्यन्तु ज्ञानेन ज्ञानात् ज्ञानस्य इत्यत्र टाङ्गसिङ्गसाङ्मिनात् स्यात् इत्यनेन सूत्रेण अत्र आदेशाः भवन्ति। तेन ज्ञानेन ज्ञानात् ज्ञानस्य इत्यादि रूपाणि भविष्यन्ते। ज्ञेर्यः यः भवति तु ज्ञानाय। पूर्णप्रक्रिया रामवत् एव अस्ति। अतो विशेष इत्यनेन सूत्रेण विशः तस्य स्थाने एस् इति भवति। तेन भविष्यति ज्ञानैः इति रूपम्। बहुवचने झल्लेत् इत्यनेन बहुवचने एकारः भविष्यति। तदा भविष्यति ज्ञानेभ्यः। नामी इत्यनेन नकारात् पूर्वं नुडागमः पूर्वं भविष्यति। हर्षनद्यापो नुट्तेन सूत्रेण। और नकारस्य पूर्वम् अकारः यः वर्तते तस्य दीर्घः नामी इत्यनेन भविष्यति। तो ज्ञानानाम्। एवं कृत्वा अस्माभिः सर्वाणि रूपाणि ज्ञातुं शक्यन्ते।
साररूपेण यदि वयं प्रयोगं कुर्मः तो ज्ञानम् अस्ति, ज्ञाने स्तः ज्ञानानि सन्ति। हे ज्ञान, हे ज्ञाने, हे ज्ञानानि, ज्ञानं पश्यामि, ज्ञाने पश्यामि, ज्ञानानि पश्यामि, ज्ञानेन जीवनं धन्यं भवति, ज्ञानाभ्यां जीवनं धन्यं भवति, ज्ञान ही जीवनं धन्यं भवति। ज्ञानाय प्रयत्नः कर्तव्यः भवति, ज्ञानाभ्यां प्रयत्नः कर्तव्यः भवति, ज्ञानेभ्यः प्रयत्नः कर्तव्यः भवति। ज्ञानात् जीवनं सफलं भवति, ज्ञानाभ्यां जीवनं सफलं भवति, ज्ञानेभ्यः जीवनं सफलं भवति। ज्ञानस्य कृते जीवामः, ज्ञानयोः कृते जीवामः, ज्ञानानां कृते जीवामः। ज्ञाने मम निष्ठा वर्तते, ज्ञानयोः मम निष्ठा वर्तते, ज्ञानेषु मम प्रीतिः वर्तते। एवं वयं प्रयोगान् अपि कृत्वा आत्मनः विकासं कर्तुं शक्नुमः। एवं अजन्त नपुंसकलिङ्गे अनेके शब्दाः सन्ति। अग्रे अपि वयं कांश्चन शब्दान् पश्यामः। शब्दः वर्तते कतर शब्दः इति। अत्र पश्यामः किं किं सूत्रं प्रवर्तिष्यते। एकमस्ति अदट् तरादिभ्यः पञ्चभ्यः। अत्र एभ्यः डटर, डटम, अन्य, अन्यतर, इतर, इन शब्दों से स्त्रीलिंग नपुंसक लिंग में सु और अम को अदट आदेश होता है। इन शब्दों से, जो शब्द यहाँ पर 5 गिनाए गए हैं, तो इन शब्दों का मतलब है इन शब्दों का अंत में योग है, उनसे भी ये प्रत्यय हो जाएंगे। तो देखिए यहाँ पर हे कतर, कतरत, कतरत शब्द बना, जबकि बनना चाहिए कतरह, ऐसा होता तो वो अशुद्ध होता। यह सूत्र लग के उसको आदेश कर देता है, अदट आदेश करता है, तो रूप बनता है कतरत इति। तो यहाँ कतरत, कतरत, कतरे कतराणि, कतरत कतरे कतराणि एवं रूपाणि भविष्यन्ति। अत्र अदट दटरादिभ्यः पञ्चभ्यः नपुंसकाच्च आदगुणः जस्य शोषिः नपुंसकस्य झलचा सर्वनामस्थाने टाङ्गसिङ्गसाङ्मिनात् स्यात् सर्वनाम कार्यं भवति। सुपि च अतोभिषेश बहुवचने झल्लेत् ओषि च इत्यादीनि कार्याणि कृत्वा रूपं भवति कतरत् कतरद् इति। रूपद्वयं भवति। रूपाणि वयं द्रष्टुं शक्नुमः, तस्य प्रयोगे वयं सामर्थ्यं धारयितुं शक्नुमः। कतरत् कतरत् कतरे कतराणि, हे कतरत् हे कतरत् हे कतरे हे कतराणि, कतरत् कतरत् कतरे कतराणि। प्रथमा द्वितीयायां भेदः भवति, संबोधने च भवति। कतरेण कतराभ्यां कतरैः, कतरस्मै कतराभ्यां कतरेभ्यः, कतरस्मात् कतरस्मात् कतराभ्यां कतरेभ्यः, कतरस्य कतरयोः कतरेषां, कतरस्मिन् कतरयोः कतरेषु। कतरत् जनः वर्तते, कतरत् मित्रमस्ति, कतरे मित्रे स्तः, कतराणि मित्राणि सन्ति। एवं प्रयोगः अपि अस्माभिः साधुतया विधातुं शक्यते। एवमेव अन्यत् शब्दस्य अपि अन्यतमम् अन्यतमे अन्यतमानि, अन्यतमम् अन्यतमे अन्यतमानि, अन्यतमम् अन्यतमे अन्यतमानि, अन्यतमेन अन्यतमाभ्याम् अन्यतमैः, अन्यतमाय अन्यतमाभ्याम् अन्यतमेभ्यः, अन्यतमात् अन्यतमाभ्याम् अन्यतमेभ्यः, अन्यतमस्य अन्यतमयोः अन्यतमानाम् अन्यतमे अन्यतमयोः अन्यतमेषु। एवं रूपाणि अस्माभिः द्रष्टुं शक्यन्ते, तेषां प्रयोगः च अस्मद्व्यवहारे कर्तुं शक्यते। एवं च श्री पा शब्दः वर्तते, तत्र हर्षो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण हर्षत्वं भवति, तेन श्रीपम् इति भवति। अं भविष्यति पुनः पूर्वप्रक्रियावत् एव वयं कुर्मः। श्रीपं श्रीपे श्रीपाणि, हे श्रीपं हे श्रीपे हे श्रीपाणि, श्रीपं श्रीपे श्रीपाणि, श्रीप्रेण इत्यादिकानि रूपाणि तु रामवत् एव भविष्यन्ति। अर्थात् केवलम एकम ह्रस्वो नपुंसके प्रातिपदिकस्य, अर्थात यदि दीर्घान्तं किमपि नपुंसकलिङ्गे कश्चन यदि शब्दः वर्तते, तस्य यदि रूपाणि वयं साधयामः तर्हि तद् ह्रस्वत्वं धारयति। अतः भवति श्रीपं श्रीपे श्रीपाणि। एवमेव रूपाणि भविष्यन्ति। एतस्य प्रयोगमाध्यमेन वयम् अस्मत् प्रयोगबाहुल्यम् आनेतुं शक्नुमः। एवं आरम्भे एव अस्माभिः नपुंसकलिङ्गशब्दाः विवृताः आसन्। एवं बारी शब्दः इकारान्त नपुंसकलिङ्गशब्दः वर्तते। विस्तरात् अत्यन्त संक्षेपेण उच्यते। वारीधन सु इति अस्ति,
लोपः भवति तर्हि रूपं भविष्यति वारि। वारिणी इति रूपः वर्तते। पश्यन्तु अत्र सूत्रमस्ति इकोचि विभक्तौ। इतनेन सूत्रेण इगन्तस्य क्लीवस्य नुम् अचि विभक्तौ नुम् भविष्यति, तदा रूपं भविष्यति वारिणी इति। षि तेनैव आयास्यति, तो वारिणी तथैव वारिणी इति रूपाणि भविष्यन्ति। एवं कृत्वा वयं वारि शब्दस्य अपि रूपाणि द्रष्टुं शक्नुमः। तदा च तृतीयायाः एकवचने रूपं भवति। आङ्गो न इति सूत्रम् अत्र प्रविश्यते, अतः न भविष्यति, तेन रूपं भविष्यति वारिणा इति रूपम्। एतद् अस्माभिः अवश्यं ज्ञेयं भवति। अग्रे वयं पश्यामः, एतद् रूपेण वयम् इत्यादीनां शब्दानां माध्यमेन, नपुंसकलिङ्गान्तशब्दानां माध्यमेन अस्मद्व्यवहारसौष्ठवम् आनेतुं शक्नुमः। अनेकान् शब्दान् वयं दृष्टवन्तः। ज्ञानविकासदृष्ट्या अग्रे अपि अन्यान् शब्दान् वयं कालान्तरे द्रष्टुम् अवगन्तुं च शक्नुमः। इत्येव उक्त्वा धन्यवादः। नमो नमः। नमस्कारः।